नमस्कार शारीरिक व्याधी वेदना यांच्या निवारणाकरता नानाविध श्लोक तसेच मंत्रांच्या रचना प्राचीन भारतीय वाङ्मयामध्ये आढळतात अनेक ऋषी मुनी साधू संत यांनी वेगवेगळ्या काळात हे श्लोक उद्धृत केलेले आहेत अशा काही निवडक श्लोकांचे संग्रहित पद्धतीने सादरीकरण करण्याचा हा प्रयत्न ऐकूया तर रोग श्लोक। श्री गणेशाय नमः अच्युतानन्द गोविन्द नामोच्चारणभेषजात् नश्यन्ति रोगा सत्यं सत्यं वदाम्यहं शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषधैजान्न भीतोऽयं वैद्यो नारायणो हरिः सुमीनाक्षिपदे शम्भो सोमसुन्दरनायक इमाम् आपदमुत्पन्नां प्रभो आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः विमुक्त विमुक्तदुःखा सुखिनो भवन्ति बालाम्बिकेश वैद्येश भवरोगहरेति च जपेनामत्रयन्नित्यं महारोगनिवारणं पञ्चापगेश जपेष प्रणतार्तिहरेति च जपेन्नामत्रयं नित्यम् पुनर्जन्म न विद्यते अपस्मारकुष्ठक्षयाशप्रमे अज्ज्वरोन्मादगुल्मालिरोगा महन्तः पिशाचाश्च सर्वे भवत्पत्रभूतिं विलोक्य क्षणातारकारे ध्वन्ते किरीन्तो मङ्गेभ्यः हृदि त्वामादत्ते हिमकरशिलामूर्तिविवयः ससर्पाणान् दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया इति रोगनिवारणश्लोका